शारदा दशाकस्तोत्रम् करवाणि वाणि किं वा जगति प्रचयाय धर्ममार्गस्य कथयाशु तत्करोम्यहमहर्निशं तत्र मा कृता विषयं गणनां विदाय मत्कृतपापानां किं धृताक्षमालिकया तान्ताद्याप्य समाप्तेर्निश्चलतां पाणिपङ्कजे दत्से विविधाशया मदीयं निकटं दूराज्जनाः समायान्ति तेषां तस्याः कथमिव पूर्णमहमम्ब सत्वरं कुर्यां गतिजितमरालगर्वां मतिदानदुरन्दरां प्रणमेभ्यः यतिनाथसेवितपदामतिभक्त्या नौमि शारदां सदयां जगदम्बां नगतनुजादावसहजां जातरूपतनुवल्लीं नीलेन्दीवरनयनां बालेन्दुकचां नमामि विधिजायां बारो भारति न स्याद्वसुधायस्तद्वद्वम्ब कुरु शीघ्रं नास्तिकता नास्तिकता करणात्मकारुण्यदुग्धवाराशे निकटे वसन्तमनिशं पच्चिनमपि पालयामि करतोऽहं किमु भक्तियुक्तलोकानिति बोधार्थं करे सुखं दस्ते शृङ्गादिस्थितजनतामनेकर रोगैरुपधृतां वाणी विनिवार्य सकलरोगान् पालय करुणार्द्रदृष्टिपातेन मद्विरहादतिभीतां मदेक शरणानतीव दुःखार्तान् मयि अधिकरणा तव भो पालय शृङ्गाद्रिवासिनो लोकान् सदनमहेतु कृपया रदनविनिर्धूत कुन्दगर्वालिं मदनान्तक सहजातां सरसिज भवभामिनीं यदा कलये।